श्रीहरिः वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। ॐ श्रीपरमात्मने नमः। श्रीमद्भगवद्गीता अथ पञ्चदशोऽध्यायः। श्रीभगवानुवाच। फस्ट् श्लोकम्। ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। सेकेण्ड् श्लोकम्। अधश्चोध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रबालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि न मनुष्यलोके। थर्ड श्लोकम्। न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्कशस्त्रेण दृढेन छित्त्वा। फोर्थ श्लोकम्। ततः पदं तत्परिमार्गितं वै यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृता पुराणी। फिफ्थ श्लोकम्। निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैर्गच्छन्त्यमूढाः पदमव्ययं तत्। सिक्स्थ श्लोकम्। न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। सेवेंथ श्लोकम्। ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति। एय्थ श्लोकम्। शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्। नाइन्थ श्लोकम्। श्रोत्रं चक्षुस्सर्पणं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते। 10th श्लोकम्। उत्क्रामन्तं स्थितं वापि भुज्ञानं वा गुणान्वितं विमूढानानुपश्यन्ति ज्ञानचक्षुषः